प्रिय प्रेक्षकाः नमस्ते। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः सप्तषष्टितम श्लोकः अहमत्र पठामि। इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि। अथ श्लोकस्यास्य पदच्छेदः। इन्द्रियाणां हि चरतां यद् मनः अनुविधीयते तद् अस्य हरति प्रज्ञां वायुः नावम् इव अम्भसि। अथ अन्वयः। चरताम् इन्द्रियाणां मध्ये यद् मनः अनुविधीयते तद् अस्य प्रज्ञाम् अम्भसि नावं वायुः इव हरति हि। अनन्तरं श्लोकस्य अस्य सारांशश्च भवन्तः शृण्वन्तु। स्वैर्येण विषयेषु सञ्चरन्तम् अवशीकृतानाम् इन्द्रियाणाम् उपरि यस्य मनः समत्वेन सञ्चरति ते इन्द्रियाणि अस्य प्रज्ञां येन प्रकारेण समुद्रे वायुना नावं कर्षति तेनैव प्रकारेण मनः हरति। धन्यवादः।